अथैकोनपञ्चाशः सर्गः। रामोऽपि रात्रिशेषेण तेनैव महदन्तरम् जगामपुरुषव्याघ्रः पितुराज्ञामनुस्मरन् तथैव गच्छतस्तस्य व्यपायाद्रजनी शिवा उपास्यतु शिवाम् सन्ध्याम् विषयानत्यगाहता ग्रामान् विकृष्टसीमान्तान् पुष्पितानि वनानि च पश्यन्नति ययौ शीघ्रम् शनैरिव हयोत्तमैः शृण्वन् वाचो मनुष्याणाम् ग्रामसंवासवासिनाम् राजानन्दिग्धशरथम् कामस्य वशमास्थितम् हा नृशंसाद्य कैकेयी पापानुबन्धिनी तीक्ष्णा सम्भिन्नमर्यादा तीक्ष्णकर्मणि वर्तते या पुत्रमीदृशम् राज्ञः प्रवासयति धार्मिकम् वनवासे महाप्राज्ञम् सानुक्रोशम् जितेन्द्रियम् कथम् नाम महाभागा सीता जनकनन्दिनी सदा सुखेष्वभिरता दुःखान्यनुभविष्यति अहो दशरथो राजा निःस्नेहस्वसुतम् प्रति प्रजानामनघम् रामम् परित्यक्तुमिहेच्छति एतावाचो मनुष्याणाम् ग्रामसंवासवासिनाम् शृण्वन्नति ययौ वीरः कोसलान् कोसलेश्वरः ततो वेदश्रुतिम् नाम शिववारिवहाम् नदीम् उत्तीर्याभिमुखः प्रायादगस्त्याध्युषिताम् दिशम् गत्वा तु सुचिरम् कालम् ततः शीतवहाम् नदीम् गोमतीम् गोयुतानूपामतरत्सागरङ्गमाम् गोमतीम् चाप्यतिक्रम्य राघवः शीघ्रगैर्हयैः मयूरहंसाभिरुताम् ततारस्यन्दिकाम् नदीम् समहीम् मनुना राज्ञा दत्तामिक्ष्वाकवे पुरा स्फीताम् राष्ट्रवृताम् रामो वैदेहीमन्वदर्शयत् सूत इत्येव चाभाष्य सारथिम् तमभीक्ष्णशः हंसमत्तस्वरः श्रीमानुवाच पुरुषोत्तमः कदाहम् पुनरागम्य सरैवाः पुष्पिते वने मृगयाम् पर्यटिष्यामि मात्रा पित्रा च सङ्गतः नात्यर्थमभिकाङ्क्षामि मृगयाम् सरयूवने रतिर्ह्येषा तुला लोके राजर्षिगणसम्मता राजर्षीणाम् हि लोकेऽस्मिन् रत्यर्थम् मृगयावने काले कृताम् ताम् मनुजैर्धन्विनामभिकाङ्क्षिताम् सतमध्वानमैक्ष्वाकः सूतम् मधुरया गिरा तम् तमर्थमभिप्रेत्य ययौ वाक्यमुदीरयन् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 49 सर्गः।